तृतीयस्कन्धः अथ अष्टमोऽध्यायः 8th chapter from श्लोका 1 मैत्रेय उवाच मैत्रेय उवाच तत्सेवनीयो बत पूर्ववंशो सत्सेवनीयो बद पूर्ववंशो यल्लोकपालो भगवत्प्रधानः यल्लोकपालो भगवत्प्रधानः बभूविथेहाजितकीर्तिमालाम् बभूविदेहाजितकीर्तिमालाम् पदे पदे नूतनयस्य भीक्ष्णम् पदे पदे नूतनयक्ष्मभीक्ष्णम् सत्सेव मैत्रेय उवाच सत्सेवनीयो वद पूर्ववंशम् यल्लोकपालो भगवत्प्रधानः बभूविदेहजितकीर्तमाला पदे पदे नूतनयस्य भीक्ष्णौ सोऽहं नृणां क्षुल्लसुखाय दुःखम् महत् प्रवर्तये भागवतं पुराणम् यदाह साक्षात् भगवान् ऋषिभ्यः आसीनमुर्व्या भगवन्तमाद्यम् सङ्कर्षणं देवमकुण्ठसत्त्वम् विवित्सवस्तत्त्वमतः परस्य कुमारमुख्या मुनयोन्वपृच्छन् आसीनं पूर्व्यां भगवन्तं मात्यौ सङ्कर्षणं देवम् अकुण्ठसत्त्वं विवित्सवं तत्त्वमतःपरस्य कुमारमुख्या मुनयोन्वपृच्छन् त्वमेव दिष्ट्यं बहुमानयन्तम् यं वासुदेवाभिधमामनन्ति प्रत्यद्रिदाक्षाम्बुजकोशमीशत् प्रत्यद्धृताक्षाम्बुजकोशमीशत् उन्मीलयन्तं विबुधोदयाय
स्वर्धुन्युदाद्रै स्वजटाकलापैः स्वर्तुन्दुरात्रै स्वजडराकल स्वर्धुन्युदाद्रैः स्वर्धुन्दुरात्रैः स्वर्धुन्युरात् स्वर्धुन्युदाद्रैः स्वर्धुन्युदात्रैः स्वजडाकलापैः स्वर्धुन्युदात्रैः स्वजडाकलापैः उपस्पृशन्तः चरणोपधानम् उपस्पृशन्तः चरणोपधानौ पद्मं यद् अर्चन्त्यहि राजकन्याः पद्मं यर्चन्ति अगिराजकन्याः पद्मं यदर्चन्ति अगिराजकन्याः सप्रेम नानाबलिभिर्वरार्थाः सप्रेम नानाबलिभिर्वरार्ताः सप्रेम नानाबलिभिर्वरार्ताः स्वदुर्युदात्रैः स्वजडाकलापैः उपस्पृशन्तः चरणोपदानौ भस्मं यदर्चन्ति अगिराजकन्याः सप्रेम नानाबलिभिर्वरार्ताः मुहुर्गृह्णन्तो वचसानुरागः फलत्पदेनास्य कृतानि तज्ञाः किरीटसाहस्रमणिः प्रवेक प्रद्योतितोद्धाम फनासहस्रम् प्रोक्तं किलैतद्भगवत्तमेन प्रोक्तं किलैतद्भगवत्तमेन प्रोक्तं किलैतद्भगवत्तमेन निवृत्तिधर्माभिरताय तेन निवृत्तिधर्माभिरताय तेन सनत्कुमाराय स चाह पृष्टः सनत्कुमाराय स चागपृष्टः साङ्ख्यायनायाङ्गधृतव्रताय साङ्ख्यायनायाज्ञधृतव्रताय साङ्ख्यानयायाङ्गधृतव्रताय प्रोक्तं किलैतद्भगवत्तमेन निवृत्तिधर्माभिरताय तेन सनत्कुमाराय स चागपृष्टः साङ्ख्यायनायाङ्गधृतव्रताय साङ्ख्यायनः पारमहंस्य मुख्यः विवक्षमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवेन्विताय पराशरायात बृहस्पतेश्च
प्रोवाच मह्यं स दयालुरुक्तः प्रोवाच मह्यं सदयालुरुक्तः प्रोवाच मह्यं सदयालुरुक्तः मुनिः पुलस्त्येन पुराणमाद्यम् मुनिः पुलस्त्येन पुराणमाद्यं मुनिः पुलस्त्येन पुराणमाद्यं सोऽहं तवैतत् कथयामि वत्स सोऽहं तवैतत् कथयामि वत्स सोऽहं तवैतत् कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय श्रद्धालवे नित्यम् अनुव्रताय श्रद्धालवे नित्यम् अनुव्रताय प्रोवाच मह्यं सदयालुरुक्तः मुनिः पुलस्त्येन पुराणमाद्यं सोऽहं तवैतत् तवैतत् कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय उदाप्लुतं विश्वमिदं तदासीत् यन्निद्रयामीति ददृङ्गमीलयत् अहीन्द्रतल्पेदि शयान एकः कृतक्षणस्वात्परतो निरीहः सोऽन्तः शरीरेऽर्पितभूतसूक्ष्मः सोऽन्तः शरीरेऽर्पितभूतसूक्ष्मः सोऽन्तः शरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयानः कालात्मिकां शक्तिम् उदीरयानः कालात्मिकां शक्तिम् उदीरयानः उवास तस्मिन् सलिले पदे स्वे वाच तस्मिन् सलिले पदे स्वे वाच तस्मिन् सलिले पदे स्वे यथा नलो दारुनिरुद्धवीर्यः यस्तानलो दारुनिरुद्धवीत्यः यस्तानलो दारुनिरुद्धवीत्यः सोऽन्तः शरीरेऽर्पितभूतसूक्ष्मः कलात्मिकां शक्तिं कालात्मिकां शक्तिम् उदीरयानः वास तस्मिन् सलिले पदे स्वे यथा नलो दारुनिरुद्धवीत्यः चतुर्युगानां च सहस्रमप्सु स्वपन् स्वयोदीरितया स्वशक्त्या कालाख्यया साधितकर्मतन्त्रः लोकानपीतान् ददृशे स्वदेहे तस्यार्थसूक्ष्माभिनिविष्टदृष्टेः तस्यार्थसूक्ष्माभिनिविष्टदृष्टेः
अन्तर्गतोऽर्थो रजसा तनीयान् अंतर्गतोऽर्थो रजसा तनीयान् अंतर्गतोऽर्थो रजसा तनीयान् गुणेन कालानुगतेन विद्धः गुणेन कालानुगतेन विद्धः गुणेन कालानुगतेन विद्धः तूष्यंस्तदा भिद्यतनाभिदेशात् सूक्ष्यंस्तदा विद्यधनाभिदेशात् सूक्ष्यंस्तदा तदा विद्यधनाभिदेशात् तस्यार्थसूक्ष्माभिनिविष्टदृष्टेः गदोर्थो रजसा तनीयान् गुणेन कालानुगतेन विद्धः सूक्ष्म्यंस्तदा विद्यधनाभिदेशात् सपत्नकोशः सहसोततिष्ठत् कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत्सलिलं विशालम् विद्योतयन्नर्कैवात्मयोनिः तल्लोकपद्मं सहु एव विष्णुः तल्लोकपद्मौ सौ एव विष्णुः सल्लोकपद्मौ सौ तल्लोकपद्मं सल्लोकपद्मौ तल्लोकपद्मौ सौ एव विष्णुः तल्लोकपद्मौ सौ एव विष्णुः प्राविविशत् सर्वगुणावभासम् प्राविविशत् सर्वगुणावभासौ प्राविविशत् सर्वगुणावभासौ तस्मिन् स्वयं वेदमयो विधाता तस्मिन् स्वयं वेदमयो विधाता तस्मिन् स्वयं वेदमयो विधाता स्वयंभुवं यं स्म वदन्ति सोऽभूत् स्वयंभुवं यं स्ववदन्ति सोऽभूत् स्वयंभुवं यं स्ववदन्ति सोऽभूत् तल्लोकपद्मौ सौ एव विष्णुः प्राविविशत् सर्वगुणावभासौ तस्मिन् स्वयं वेदमयो विधाता स्वयंभुवं यं स्म वदन्ति सोऽभूत् तस्यां स चाम्बोरुहकर्णिकायां अवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि विवृत्तनेत्रः चत्वारि लेभेनुदिशं मुखानि तस्यां स चाम्बोरुहकर्णिकाया तस्माद्युगान्तश्वसनावगूर्णजलोर्विचक्रात् सलिलाद्विरूढम् तस्मात् युगान्तस्वसनावत्कूर्णजलो
जलोर्मिचक्रासलिलात् विरुद्धं तस्मात् गुणान्तस्वसनावगूर्णे जलोर्मिचक्रासलिलात् विरूढम् उपाश्रित कञ्जमुलोकतत्त्वम् उपासित कञ्चमुलोकतत्त्वम् उपासित कञ्चमुलोकतत्त्वम् न आत्मानमद्धाविददादिदेवः न आत्मानमद्धा आविदत्ताविदे न आदिदेवः आत्मानमद्दाविददादिदेवः न आत्मानमत् न आत्मानमद्दाविदत्तादिदेवः न आत्मानमत्ताविदत्ताविदादिदेवः तस्मात् गुणान्तस्वसनावगूर्ति जलोर्मिचक्रासलिलात् निरूढम् उपासित कञ्चमुलोकतत्त्वं नात्मानदत्ताविदत् अविदत्ति देवः न आत्मानमद्दाविददादिदेवः न आत्मानमत्ताविदत्तादिदेवः न आत्मानमद्दाविदत्तादिदेवः स एष योऽसौ अहम् अब्जपृष्ठ एतत् कुतो वाब्जमनन्यदप्सु अस्ति ह्यदस्तात् इह किञ्चनैतत् अधिष्ठितं यत्र सतानुभाव्यम् स इत्थमुद्वीक्ष्य तदब्जनालनाडीभिरन्तर्जलमाविवेश स इत्थम् उदवीक्ष्य तत्तब्जनालनाडी स इत्थम् उद्वीक्ष्य अब्जनालनाडीभिरन्तर्जलमाविवेश स इत्थम् उद्वीक्ष्य नाडीभिरन्तर्जलमाविवेश नार्वागतस्तत्खरनालनालनाभिं विचिन्वन्तदविन्दता जहान् नार्वागदस्य तत्करणालनालनाभिं विचिन्वंस्तत्तविन्तदाजः नार्वागद तत्करणालनालनाभिं विचिन्वंस्तत् अविन्ददाजः स इत्थम् उद्वीक्ष्य नाडीभिरन्तर्जलमाविवेश नार्वागदसं तत्करणालनालनाभिं विचिन्वंस्तत् अविन्ददाजः तमस्य पारे विदुरात्मसर्गम् विचिन्वतो भूत्सु महान्त्रिनेभिः यो देहबाजा भयनीरयानः परीक्षिणोत्यायुरजस्य हेतिः
नमः। श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेत सद्गुरु महाराज की जय।